दयाकर सभापते तव तु बिल्वपत्रादिभिः समर्च्य पदपङ्कजम् सुलभमेव कैवल्यदम् कदाहमभवम् धियो विषयलम्पटोऽज्ञः कथम् चिदम्बर महानटम् हृदि विचिन्तये सन्ततम् न चास्मि कुशलस्मृतौ स्मृतिपुराणकाव्येषु वा कलासु विविधासु वा परिचितोऽस्म्यहम् नैव भोः कथम् नु मयि भूभुजाम् भवतु हर्षपूरस्वतः चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् नटेश सुरपूजितम् तव तु कुञ्चिताङ्घ्रिम् जनाः विचिन्त्य सकलेप्सितम् समुपयन्ति भक्ता न किम् कथम् नु विषयोन्मुखः शिवकपर्दिनम् सन्ततम् चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् सदाशिव भवान् स्मृतः क्षणिकतोऽपि सर्वार्तिः विना समयदेशकालः भाग्यहीनस्त्वयम् त्वदीय परिचिन्तन रहित नष्ट जन्मा सदा चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् त्वमेव जनको मम त्वमसि मे प्रसूरुन्मनाः त्वमेव सुहृदुत्तमः त्वमसि सूनुरादादयः भवन्तमगजाधिप त्रिदश सार्वभौमत्वकम् चिदम्बर महानटम् हृदि विचिन्तये सन्ततम् मृकण्डुतनयम् पुरा शमनपाश सम्पीडितम् यदीय पदपङ्कजम् शरणमेवावापस्वकम् निहत्य यमुनाग्रजम् शितगमत्रिशूलेन तम् चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् उमासखचिदात्मकम् तव तु दिव्यरूपम् विभो हृदन्तर निविष्टमप् अहमपारयन्वीक्षितुम् मुधैव विचरन् बहिर्व्यपनयंश्च कालम् कदा चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् विमृश्य मयि किल्बिषान् अवधुनोत्ययम् नार्हति प्रकाममतिदुष्टधीः मम पदाब्जयोः संसृजम् इति क्षिपसि चेत् प्रभो कमुपयामि भीतस्त्वतः चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् जनाः कति कतित्रिगो सकल वेद सारात्मकम् पुरातन जनः कृते सुकृत वञ्चयैस्त्वाम् किल समर्च्य कृतिनो न किम् दुरितकृत् कथम् त्वामहम् चिदम्बर महानटम् हृदि विचिन्तये त्वामहम् पतञ्जलि तपः फलम् मुनिजनौघ जीवातुकम् प्रपन्न जनकल्पकम् विधिहृदब्ज संवासिनम् सुपूजितमहर्निशम् श्रुतिपथैकनिष्ठैर्द्विजैः चिदम्बर महानटम् हृदि विचिन्तये त्वामकम् डमरुकमृगरोचेष्केशरोचिष्णुपाणिः दरहसित विरजन् मञ्जुळास्याम्बुजश्रीः दयाकर सभापते दयाकर सभापते तव तु बिल्वपत्रादिभिः समर्च्य पदपङ्कजम् सुलभमेव कैवल्यदम् कदाहमभवम् धियो विषयलम्पटोऽज्ञः कथम् चिदम्बर महानटम् हृदि विचिन्तये सन्ततम् न चास्मि कुशलस्मृतौ स्मृतिपुराणकाव्येषु वा। सदञ्चितमुदञ्चितनिकुञ्चितपदं जलजलं चलितमञ्जुकटकम्। सदञ्चितमुदञ्चितनिकुञ्चितपदं जलजलं चलितमञ्जुकटकम्। पतञ्जलिदृगञ्जनमनञ्जनमचञ्चलपदं जननभञ्जनकरम्। कदम्बरुचिमम्बरवसम्परममम्बुदकदम्बकविडम्बकगलम्। चिदम्बुधिमणिं बुधहृदं भज रविं परचिदम्बरनटं हृदि भजे। चिदम्बुधिमणिं बुधहृदं भुज रविं परचिदम्बरनटं हृदि भजे। हरं त्रिपुरभञ्जनमनन्तकृतकङ्कणमगन्तदयमन्तरहितम्। विरिञ्चि सुरमं हति पुरद्धर विचिन्तितपदं करुणचन्द्रमकुटम्। परं पदविकन्दितयमं भसितमण्डिततमो मदनवाचनपरम्। चिरातनममुं प्रणवसचितनिधिं परचिदम्बरनटं हृदि भजे। चिरातनममुं प्रणवसचितनिधिं परचिदम्बरनटं हृदि भजे। अनन्तमखिलं जगदभङ्गगुणतुङ्गममतं द्रुतविदुं सुरचरी। तरङ्गणिकुरुम्बधृतिलं पटजटं शमनदं भसुहरं भवहरं। शिवं दशदिगन्तरविजृम्भितकरं करलसन्मृगशशिं पशुपतिं। हरं शशिधनञ्जय पतङ्गयनसं परचिदम्बरनटं हृदि भजे। परं सुरवरं पुरहरं पशुपतं जनिततन्तिमुखषण्मुखमहम्। मृदं कनकपिङ्कळजटं सनकपङ्कजरविं सुमनसिं हिमरुचिं। अळङ्गमनसं जलधिजन्मकरलं कबलयन्तमधुकलं गुणनिधिं। सनदवरदं शमितमिदुवदनं परचिदम्बरनटं हृदि भजे। सनदवरदं शमितमिदुवदनं परचिदम्बरनटं हृदि भजे। हृदि भजे। इति स्तवममुं भुजगपुङ्गवकृतं प्रतिदिनं पठति यत्कृतमुख। सदा प्रभुपदद्वितीयदर्शनपदं सुललितं चरणशृङ्गरहितं। सरप्रभवसम्भव हरिपतिहरि प्रमुख दिव्यनुत शङ्करपदं। सगच्छति परं न तु जनुर्जलनिधिं परदुःखजनकं दुरिधतम्। सगच्छति परं न तु जनुर्जलनिधिं परमदुःखजनकं दुरिधतम्। सगच्छति परं न तु जनुर्जलनिधिं परमदुःखजनकं दुरिधतम्। परमदुःखजनकं दुरिधतम्। परमदुःखजनकं दुरिधतम्। கற்பூரமும் ஒன்றை போல் இருந்தாலும் எங்கும் பெரிதாய் கற்பூரம் தனை சொல்வார். அப்படி போல் அநேகத்தலம் இருந்தாலும் அந்த அல்லல் வினை தொலைக்கும் தில்லை பதிக்கு நேரோ ஆடும் சிதம்பரமோ. ஓ ஆடும் சிதம்பரமோ. ஓ ஆடும் சிதம்பரமோ. ஓ ஆடும் சிதம்பரமோ. ஐயன் கூத்தாடும் சிதம்பரமோ. ஓ ஆடும் சிதம்பரமோ. ஐயன் கூத்தாடும் சிதம்பரமோ. ஓ ஆடும் சிதம்பரமோ. ஐயன் கூத்தாடும் சிதம்பரமோ.